अग्रे वायव्याने आरण्याश्च ये तस्मात् यज्ञात् सर्वभूतः रुचः सामानि जग्निरे छन्दागंसि जग्निरे तस्मात् जाता अजावयः यत्पुरुषं जगतो अभिदायकल्पयन् मुखं किमस्य गौबाहो आपूरूपादामुच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः ऊरोदस्य यद्वैश्यः तद्भागं शूरो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणोरायुरजायत नाभ्या आसीदन्तरिक्षं शीर्ष्णोऽद्यौ समवर्तत पश्चात् भूमिर्षश्रोत्रात् अकल्पयन् वेदाहमेकं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः कामानि कृत्वा गाथा पुरस्तात् यमुना जहार शक्रः प्रविद्वान् प्रतिशश्चतुष्टः त्वमेवं विद्वान् अमृतैः भवति अन्यः पन्था अयसाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् देहनाकं महिमानः सचन्ते यत्र पूर्वे साध्या सन्ति देवाः अभ्यस्सन्धु तत्पृथिव्यैरसाश्च विश्वकर्मणः समवर्ततादि तस्य त्वर्ता विदधद्रूपमेति यस्य पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसत्पुराणं सर्वाणि रूपाणि विचित्य धीरः कामानि कृत्वा अभिवदयतास्ते गाता पुरस्तात् यमुना जहार शक्रप्रविद्वान् अमृतश्च त्वमेवं विद्वान् अमृतैव भवति अन्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिम् मरीचीनां पदमिच्छन्ति वेदसः यो देवेभ्यः आतपति यो देवानां पुरोहितः यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मये रुचं ब्राह्मं तदनयन्तः देवाग्रे तदब्रुवन् यस्वैवं ब्राह्मणो विद्यात् यस्य देवाभ्यसन्वशे भीष्टते लक्ष्मीश्च पत्न्योः अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्यात्तम् इष्टं मनीषाणाम् अहं मनीषाणां सर्वं मनीषाणां हरिः ओम् सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवम् विश्वं नारायणं देवम् अक्षरं परमं प्रभुं विश्वतः परमं नित्यं विश्वं नारायणं हरिम् विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति विश्वस्यात्मेश्वरं शाश्वतं शिवमच्युतं नारायणं महाज्ञेयं
विश्वात्मानं परायणं नारायणपरं ब्रह्मं नारायणपरः नारायणपरो ज्योतिरात्मा नारायणपरः यच्च किञ्चित् जगत् यस्मिन् दृश्यते श्रूयतेऽपि वा अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणस्थिता अनन्तमव्ययं कविगं समुद्रे तं विश्वशम्भुवम् पद्मकोशप्रतीकाशगं हृदयं चाव्यतोमुखम् अतो नाव्यामुपरितिष्ठति हृदयं तद्विजानीयात् विश्वस्यायतनं महत् सन्तसगं विसराभिस्तुलं वत्याकोशसन्निधम् तस्यान्ते सुशिरगं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितम् तस्य मध्ये महानग्निर्विश्वाचिर्विश्वतोमुखः सोऽग्रभुग्विभजन् तिष्ठन्नाहारमचरः कविः सन्तापयति त्वं देवावादतमस्तकं तस्य मध्ये वह्निः पावनीयोऽव्यवस्थितः लीलतो यतमध्यस्था विद्युल्लेखे भवास्वरा सोऽक्षरः परमस्वराट् जगं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गळम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमः ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् नारायणाय विद्महे वासुदेवाय धीमहि